नमो भगवते वासुदेवाय। श्रीशुक उवाच वितथस्य सुतो मन्युर्बृहत्क्षत्रो जयस्ततः महावीर्यो नरो गर्गः संकृतिस्तु नरात्मजः गुरुश्च रन्तिदेवश्च संकृतेः पाण्डुनन्दन रन्तिदेवस्य हि यश इहामुत्र च गीयते वियद्वित्तस्य ददतो लब्धं लब्धं बुभुक्षतः निष्किञ्चनस्य धीरस्य सकुटुम्बस्य सीदतः व्यतीजुरष्टचत्वारिंशदहान्यपि बतः किल घृतपायसंयावं तोयं प्रातरुपस्थितम् कृच्छ्रप्राप्तकुटुम्बस्य क्षुत्रिभ्याञ्जातवेपथोः अतिथिर्ब्राह्मणः काले भोक्तुकामस्य चागमत् तस्मै संव्यभजत्सोन्नमादृत्य श्रद्धयान्वितः हरिं सर्वत्र सम्पश्यन् स भुक्त्वा प्रययौ द्विजः अथान्यो भोक्ष्यमाणस्य विभक्तस्य महीपते विभक्तं व्यभजत्तस्मै वृषलाय हरिं स्मरन् याते शूद्रेतमन्योगादतिथिष्वभिरावृतः राजन्मे दीयतामन्नं सगणाय बुभुक्षते स आदृत्यावशिष्टं यद्बहुमानपुरस्कृतम् तच्च दत्त्वा नमश्चक्रेष्वभ्यश्वपतये विभुः पानीयमात्रमुच्छेषं तच्चैकपरितर्पणम् पास्यतः पुल्कसोऽभ्यागादपोदेह्यशुभस्य मे तस्य तां करुणां वाचन्निशम्य विपुलश्रमां कृपया भृशसन्तप्त इदमाहामृतं वचः न कामयेऽहं गतिमीश्वरात् परामष्टर्धियुक्तामपुनर्भवं वा आर्तिं प्रपद्येऽखिलदेहभाजामन्तस्थितो येन भवन्त्यदुःखाः क्षुत्रिश्रमो गात्रपरिश्रमश्च दैन्यं क्लमः शोकविषादमोहाः सर्वे निवृत्ताः कृपणस्य जन्तोर्जिजीविषोर्जीवजलार्पणान्मे इति प्रभाष्य पानीयं म्रियमाणः पिपासया पुल्कसाया ददाद्धीरो निसर्गकरुणो नृपः तस्य त्रिभुवनाधीशाः फलदाः फलमिच्छताम् आत्मानन्दर्शयाञ्चक्रुर्माया विष्णुविनिर्मिताः स वै तेभ्यो नमस्कृत्य निस्सङ्गो विगतस्पृहः वासुदेवे भगवति भक्त्या चक्रे मनः परम् ईश्वरालम्बनं चित्तं कुर्वतोऽनन्यराधसः मायागुणमयी राजन् स्वप्नवत् प्रत्यलीयत तत्प्रसङ्गानुभावेन रन्तिदेवानुवर्तिनः अभवन् योगिनः सर्वे नारायणपरायणाः गर्गाच्छिनिस्ततो गार्ग्यः क्षत्राद् ब्रह्मह्यवर्तत दुरितक्षयो महावीर्यात् तस्य त्रय्यारुणिः कविः पुष्करारुणिरित्यत्र ये ब्राह्मणगतिं गताः बृहत्क्षत्रस्य पुत्रो भोद्धस्ति यद्धस्तिनापुरम् अजमीढो द्विमीढश्च पुरुमीढश्च हस्तिनः अजमीढस्य वंश्यास्युः प्रियमेधादयो द्विजाः अजमीढाद्बृहदिषुस्तस्य पुत्रो बृहद्धनुः बृहत्कायस्ततस्तस्य पुत्र आसीज्जयद्रथः तत्सुतो विशदस्तस्य सेनजित्समजायत रुचिराश्वो दृढः नुः काश्यो वत्सश्च तत्सुताः रुचिराश्वसुतः पारः पृथुसेनस्तदात्मजः पारस्य तनयो नीपस्तस्य पुत्रशतन्त्वभूत् सकृत्व्यां शुककन्यायां ब्रह्मदत्तमजीजनत् स योगीगविभार्यायां विश्वक्सेनमधात्सुतं जैगीषव्योपदेशेन योगतन्त्रं चकारः
उदक्स्वनस्ततस्तस्माद्भल्लादो बार्हदीशवाः यवीनरोद्विमीढस्य कृतिमांस्तत्सुतस्मृतः नाम्ना सत्यधृतिर्यस्य दृढनेमिः सुपार्श्वकृते सुपार्श्वात् सुमतिस्तस्य पुत्रः सन्नतिमांस्ततः कृतिर्हिरण्यनाभाद्यो योगं प्राप्य जगौ स्म षट् संहिताः प्राच्यसाम्नां वैनीपोह्युग्रायुधस्ततः तस्य क्षेम्यः सुवीरोऽथ सुवीरस्य रिपुञ्जयः ततो बहुरथो नाम पुरुमीढो प्रजोऽभवत् नलिन्यामजमीढस्य नीलशान्तिः सुतस्ततः शान्तेः सुशान्तिस्तत्पुत्रः पुरुजोऽर्कस्ततोऽभवत् भर्म्याश्वस्तनयस्तस्य पञ्चाशन्मुद्गलादयः यवीनरो बृहदिषुः काम्पिल्यः सञ्जयः सुताः भर्म्याश्वः प्राह पुत्रा मे पञ्चानां रक्षणाय हि विषयाणामलमिमे इति पञ्चालसंज्ञिताः मुद्गलाद्ब्रह्मनिर्वृत्तं गोत्रं मौद्गल्यसंज्ञितम् मिथुनं मुद्गलाद्भार्म्याद्दिवो दासः पुमानभूत् अहल्याकन्यकायस्यां शतानन्दस्तु गौतमात् तस्य सत्यधृतिः पुत्रो धनुर्वेदविशारदः शरद्वांस्तत्सुतो यस्मादुर्वशी दर्शनात् किल शरस्तम्बे पतद्रेतो मिथुनं तदभोच्छुभम् तद्दृष्ट्वा कृपया गृह्णाच्छन्तनुर्मृगयाञ्चरन् कृपः कुमारः कन्या च द्रोणपत्न्यभवत्कृपी इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे एकविंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द